नाम प्रयोग विषये वयं दृष्टवन्तः। पुल्लिङ्गम् अस्ति तर्हि अयम्, इमौ, इमे। तत्र किमस्ति? यथा अयं बालकः, है ना, इमौ बालकौ, इमे बालकाः, ऐसा प्रयोग करते हैं। अग्रे चलामः वयं। सर्वनाम प्रयोगः तत्र स्त्रीलिङ्गम्। अत्र वयं किं कुर्मः? यथा इयम्, इयं बालिका, इमे बालिके, तत्र इमाः बालिकाः, इयम्, इमे, इमाः, इयम्, इयं यह, इमे ये दोनों, इमाः ये सभी, इयम्, इमे, इमाः यह ये दोनों ये सभी, स्त्रीलिंग में। तत्र वयं कथं वाक्यरचनां कुर्मः? यदि वाक्यरचना कर्तुम् इच्छामः तो इयं राधा अथवा इयं सीता, इयं सीता, यह सीता है, इमे सीते, इमाः शीताः, ऐसा हम लोग प्रयोग कर सकते हैं। एवं प्रकारेण वयं प्रयोगं कर्तुं शक्नुमः। अग्रे पश्यन्तु बान्धवाः, भ्रातरश्च भगिन्यः। इदानीं यत् नपुंसकलिङ्गमस्ति भवन्तः पश्यन्तु। तत्र किमस्ति? यथा इदम्, इदं यः, तत्र अग्रे किमस्ति? इमे ये दोनों, इमानि ये सभी। तो वाक्य रचना करेंगे तो ज़्यादा स्पष्टता होगी। उदाहरण के माध्यम से समझते हैं बंधुओं। जैसे इदम मंदिरम, यह मंदिर है, इमे मंदिरे, ये दोनों मंदिर है, इमानि मंदिराणि, ये सभी मंदिरें हैं, बहुवचनम। समीचीनम अस्ति। तो इदम, इमे, इमानि। एक बारं पुनः भवन्तः पश्यन्तु। यथा पुल्लिङ्गम् अयम्, इमौ, इमे, स्त्रीलिङ्गम् इयम्, इमे, इमाः, नपुंसकलिङ्गम् इदम्, इमे, इमानि। किन्तु अर्थविषये भवन्तः एकवारं पुनः पश्यन्तु। त्रिषु लिङ्गेषु, अर्थात् पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे अर्थः समानमेव भवति। कः अर्थः भवति? यह, यह, ये दोनों, ये सब। पुल्लिङ्गे अपि और स्त्रीलिङ्गे अपि नपुंसकलिङ्गे अपि त्रिषु लिङ्गेषु अर्थः समानमेव भवति। समीचीनमस्ति। अवगतवन्तः खलु? अग्रे चलामः। यहाँ तक स्पष्ट है? आगे चले। अस्तु अस्तु अस्तु, धन्यवादः। स्वागतं स्वागतं, साधु। अग्रे गच्छामः वयम्। इदानीं भवन्तः पश्यन्तु। इदानीं वयं किं कुर्मः? वयं सर्वनाम शब्द प्रयोगे एव वयं प्रश्नवाचक शब्दानाम् उपरि चर्चां कुर्मः। यत्र प्रश्नवाचक तत्र भवति न, प्रश्नं कथं कुर्मः, प्रश्नं वयं कथं कुर्मः, प्रश्न कैसे करते हैं। तत्र अस्ति किम शब्दस्य पुल्लिंगे कथं भवति, किम शब्द का पुल्लिंग में कैसे बनता है। कह कौन, कौ कौन दोनों, के कौन सभी। एक बार भवन्तः पश्यन्तु। अत्र एक बारं पुनः एक बार और आप लोग ध्यान देंगे। जैसे पुल्लिंगम कह, कौ, के, कह, कौ, के, कौन कौन दोनों, कौन सब। जैसे मैं कहूँ, अहम वदामि सह रामः गच्छति, सह कः गच्छति, सह रामः गच्छति। तौ बालकौ गच्छतः या तौ बालकौ स्तः, तौ कौ स्तः, वे दोनों कौन हैं। कौ स्तः कौन है, तो तौ बालकौ स्तः, वे दोनों बालक हैं। यदि वयं वाक्य प्रयोगं कर्तुम् अग्रे गच्छामः चेत् बहु समझ में आगच्छति, बहु सरलमस्ति। इतोपि स्पष्टं भवति। इत्युक्ते ते बालकाः सन्ति, वे सभी बालक हैं। ते के सन्ति, वे सभी कौन हैं। के सन्ति, तो ते बालकाः सन्ति, वे सभी बालक हैं। समीचीनम। इसी प्रकार हम लोग प्रयोग करेंगे। कः अस्ति, रामः अस्ति। एक वचन में जवाब भी आएगा, आपका उत्तर भी आएगा। कौ स्तः, कौन दोनों हैं। रामौ स्तः अथवा बालकौ स्तः, दोनों बालक हैं, ऐसा। के सन्ति, कौन सभी हैं, तो बालकाः सन्ति अथवा रामाः सन्ति, ऐसा। पुल्लिंगे स्पष्टमस्ति। इदानीं वयं स्त्रीलिंगे चर्चां कुर्मः। स्त्रीलिंगम का, के, काः। का कौन, के कौन दोनों, काः कौन सब, है ना।
तत्र भवन्तः पश्यन्तु एवं प्रकारेण तत्र किमस्ति जैसे बालिका अस्ति, बालिका है, प्रश्नं कथं कुर्मः, का अस्ति, सा, का अस्ति, तो सा बालिका अस्ति, है ना। ते के स्तः, वे दोनों कौन हैं, ते बालिके स्तः, ताः बालिकाः, वे बालिकाएं हैं। प्रश्न होगा ताः काः, वे सभी कौन हैं, ताः बालिकाः, काः कौन, बालिकाः बालिकाएं, ऐसा। एवं प्रकारेण बान्धवाः भ्रातरश्च भगिन्यः नपुंसक लिंगे अपि वयं चर्चां कुर्मः। इसी प्रकार नपुंसक लिंग में भी चर्चा करते हैं। बहु सरलमस्ति, बहु सरलमस्ति, भवन्तः पश्यन्तु। किम के कानि, किम के कानि, तो किम जैसे कौन, के कौन दोनों, कानि कौन सब। अब हम इसका प्रयोग करेंगे, हम लोग आइए प्रयोग करते हैं। जैसे किम गच्छति, किम गच्छति क्या जाता है या क्या जा रहा है, कारयानम गच्छति, कारयानम गच्छति, कारयान गच्छति, ऐसा। द्विवचन में के गच्छतः, तो कारयाने गच्छतः, के गच्छतः, कारयाने गच्छतः। तथैव कारयानानि गच्छन्ति, बहुत से कारयान जा रहे हैं, तो कानि गच्छन्ति, कानि कारयानानि गच्छन्ति। अथवा एक वचन में रेलयानम गच्छति, सवाल करेंगे किम गच्छति, द्विवचन में रेलयाने गच्छतः, के गच्छतः, रेलयाने गच्छतः। बहुवचन में रेलयानानि गच्छन्ति, बहुत सी रेलगाड़ियां जा रही हैं, तो कानि कानि अथवा कानि गच्छन्ति, तो रेलयानानि गच्छन्ति, ऐसा। प्रयोगम अपि वयं कर्तुं शक्नुमः। समीचीनम्। इदानीं सर्वनाम प्रयोगे इति अस्माकं स्पष्टं। किम शब्दस्य पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे वयं किं वदामः, तस्य कथं प्रयोगं कुर्मः, तदपि वयम् इदानीं ज्ञातुम् अग्रे गच्छामः। इतोपि ज्ञातुम् अग्रे गच्छामः। एतत्तु वयं ज्ञातवन्तः, इतोपि ज्ञातुं वयम् अग्रे गच्छामः। अस्तु, इदानीम् एकं गीतमस्ति, किन्तु गीतम् अर्धहोरानन्तरं भविष्यति। आहत्य एक घण्टात्मिका कक्षा भवति, तत्र अर्धहोरा यदा गच्छति तदा गीतं। हाँ, इदानीम् अस्माकम् अस्मिन् कक्षायाम्, अस्यां कक्षायां वयं संख्यावाचनं कुर्मः। संस्कृतेन संख्यावाचनम्। अत्र भवन्तः पश्यन्तु, संस्कृतेन संख्यावाचनं कथं करणीयम् अथवा कैसे करना है। तो एकम, एक, है ना, एकम एक, द्वे दो, उसी प्रकार से बंधुओं त्रीणि तीन, है ना, चत्वारि चार, अग्रे किमस्ति पंच पाँच, किंतु कैसे, तो एकम द्वे त्रीणि चत्वारि और किमस्ति पंच। समीचीनम्, अवगतवन्तः। चलतु अग्रे पश्यामः। इदानीं षट्, हाँ इदानीं षट्, षट् षट् संख्या षट् अस्ति न। हाँ, तो एकम, हाँ नमः संस्कृताय रौनकः। षट्, तो एकम द्वे त्रीणि चत्वारि पञ्च षट्। इदानीं षट् संख्या अस्माकम् अभवत्। षट् पुस्तकानि, है ना। आनंद जी भवान् म्यूट करोतु, आनंद जी म्यूट करोतु। सप्त संख्या इदानीं, सप्त सात, सप्त सात, एकम द्वे त्रीणि चत्वारि, अग्रे किमस्ति पञ्च षट् सप्त इति अस्माकं सप्त संख्या। समीचीनमस्ति। पुनः एकम द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट, अग्रे अष्ट, सात के आगे पुनः अष्ट। एकम द्वे त्रीणि चत्वारि, है ना। इदानीं किमस्ति पञ्च, पुनः किमस्ति षड् सप्त अष्ट इति अष्टपर्यन्तं संख्या अस्माकम् अभवत्। पुनः एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त
अष्ट, 8 तक की संख्या। इदानीम् अग्रे नव, नव नव इत्युक्ते नव। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव इति। इदानीं पश्यन्तु, समीचीनं ज्ञातवन्तः खलु नवपर्यन्तं संख्या। इदानीम् अग्रे गच्छामः। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश, 10 पर्यन्तं संख्या अस्माकम् अभवत्। इदानीं 10 पर्यन्तं संख्या वयं गीतमाध्यमेन कथं स्मरणं कर्तुं शक्नुमः, अर्थात् गीतमाध्यमेन अपि 1 तः 10 पर्यन्तं संख्याविषये वयम् इदानीं पश्यामः। गीतमाध्यमेन वयं कथं एतत् स्मरणं करिष्यामः। पश्यन्तु भवन्तः, इदानीं शृण्वन्तु च। यथा एकम् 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 इति वदाम, एकम् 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 इति वदाम, द्वे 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 इति वदाम, त्रीणि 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 इति वदाम, चत्वारि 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 इति वदाम। अग्रे पञ्च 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 इति वदाम, षट् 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 इति वदाम, सप्त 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 इति वदाम, अष्ट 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 इति वदाम, नव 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 इति वदाम, दश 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 इति वदाम, एकम् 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 इति वदाम, द्वे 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 इति वदाम, त्रीणि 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 इति वदाम, चत्वारि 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 इति वदाम, पञ्च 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 इति वदाम, षट् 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 इति वदाम, सप्त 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 इति वदाम, अष्ट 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 इति वदाम, नव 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 इति वदाम, दश इति वदाम इति वयं संख्यां वयं पठितुं शक्नुमः। चलतु, बहु सुन्दरं गीतं महोदयः। अस्तु, धन्यवाद आनंद जी। तो वयं येन केन प्रकारेण वयं संस्कृतेन संख्याम्, अस्तु गोपालः, धन्यवाद, चलतु, कर्तुं शक्नुमः। कदाचित् भवति न, बालाः लघु भवन्ति, तो बालाः गीतमाध्यमेन एव पठितुम् इच्छन्ति। तेषां जिज्ञासा भवति कि वयं यद् पठामः तेन अस्माकं किं भवति, स्मरणे भवेत्। तो तेषां स्मरणे कथं भविष्यति, यदा ते गीतमाध्यमेन लयमाध्यमेन ते पठिष्यन्ति। और भवन्तः अपि भविष्यकाले भवन्तः एव शिक्षकाः भविष्यन्ति। केचन समाजे पाठयिष्यन्ति, केचन विद्यालये गत्वा पाठयिष्यन्ति, है न। सर्वत्र यत्र कुत्रापि भवन्तः एव अस्माकं संस्कृतसैनिकाः सन्ति। अहं तु आरम्भे एकाकी एव आसम्, किन्तु इदानीम् अहं चिन्तयामि अस्माकं पार्श्वे एतादृशाः जनाः अपि सन्ति, ये अस्माकं सहायं कुर्वन्ति। अग्रे संस्कृतक्षेत्रे अपि ते स्वस्य सहायतां करिष्यन्ति अथवा स्वस्य दायित्वस्य निर्वहणं करिष्यन्ति, एतत् नेतुम् अग्रे गमिष्यन्ति। तो भवन्तः एव समाजे परिवर्तनं श्वः आनेतुं शक्नुवन्ति। तो अद्य यदा वयं सम्यक्तया किञ्चित् एतत् अस्माकम् अवगमने भविष्यति, तदा एव वयम् एतत् कर्तुं पारयामः। चलतु अग्रे चलामः। 10 पर्यन्तं संख्या समाप्ता। इदानीं 10 के बाद में विंशतिः, 20, 30, 30, है ना, 30, 30, है ना। अग्रे पश्यन्तु भवन्तः, 30 के बाद में तत्र वयम् अग्रे, मम ध्वनिः सम्यक् अस्ति खलु, पश्यन्तु। इदानीं दूरभाषसंख्यां पठतु। तो प्रथमा दूरभाषसंख्या वर्तते यथा 8 8 षट् 0 1 4 4 5 1 9। द्वितीया दूरभाषसंख्या अस्ति 7 षट् 7 8 षट् 4 3 3, है ना, 2 5, ऐसा। पुनः तृतीया दूरभाषसंख्या अस्ति 9 9 1 0 1 4 7 षट् षट् 7।
तो अग्रे किम् अस्ति, अन्तिमम् अस्ति, अन्तिमा संख्या अस्ति, यथा 9 त्रीणि चत्वारि चत्वारि पञ्च 9 चत्वारि पञ्च पञ्च 8 इति। चलतु एकः कश्चन दूरभाषसङ्ख्यां वदतु, एकः कश्चन स्वमनसा वदतु शीघ्रं। हाँ अत्र कः अहं अस्ति? वदामि वा महोदय? हाँ वदतु भगिनी, भवती एव वदतु, पुनः शीघ्रम् अग्रे चलामः वयं। महोदय महोदय जीरो जीरो शब्दस्य प्रयोगः। हाँ तत्र शून्य वयं वदामः, शून्य इति वदामः। 8 8 षट् शून्य वदामः। शून्यं हाँ हाँ 1 4 4 5 1 9। हाँ एतत्। इदानीं किं कुर्वन्तु भवन्तः, स्वस्य दूरभाषसङ्ख्यां वदन्तु। स्वस्य दूरभाषसङ्ख्या क झटिति वदति, झटिति यः वदति सः वदति। कः वदति? हाँ 9 9 षट् 9 9 षट् 0 8 8 4 त्रीणि 0 1। हाँ यस्य अभ्यासं भवति न सः एव वक्तुमर्हति। स्वस्य दूरभाषसङ्ख्या संस्कृतेन अभ्यासः करणीयः चेदेव वयं वक्तुं शक्नुमः। चलतु अग्रे चलामः। बहु सुन्दरम्। इदानीं सुभाषितं, किन्तु वयम् अग्रे गच्छामः। महोदय हाँ